नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। सूत्रपारायणं कुर्मः। इको यणचि एचोयवायावः वान्तो यि प्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च षत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि एत्येधत्यूट्सु आटश्च उपसर्गादृतिधातौ वासुप्यापिशलेः औतोंशसोः एङिपररूपम् ओमाङोश्च उस्यपदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडितेडाचि अकस्सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नः पुंसि नादिचि दीर्घाज्जसि च वाच्छन्दसि अमिपूर्वः सम्प्रसारणाच्च एङः पदान्तादति ङसि ङसोश्च रत उत ख्यत्यात् परस्य अतोरोरप्लुतादप्लुते हशि च। तृतीयाध्यायस्य प्रथमखण्डे अस्माभिः सन्धीनां विषये कानिचन पारिभाषिकपदानि ज्ञातानि। तत्र विशिष्य त्रीणि पदानि सन्ति: संहिता, सन्धिः, सन्धिकार्यम् इति। तत्र संहिता वर्णानां सामीप्यम् उच्चारणकाले, सन्धिः सन्धिं कर्तुं तत्र संहिता भवेत् इति सामान्यं ज्ञानं। यत्र संहिता अस्ति तत्रैव सन्धेः अवकाशः। संहिता कुत्र अस्ति इति चेत् सामान्यतः यदा उच्यते तदा वर्णानां मध्ये संहिता भवति। विशिष्य त्रिषु स्थलेषु संहिता नित्या इत्युच्यते। तद्विहाय अन्यत्र संहिता विकल्पेन भवति। संहिता अस्ति चेत् तत्र सन्धिः भवितुमर्हति यदा वर्णविकारः भवति। यदा वर्णानां परस्परं सन्निहिततया उच्चारणं क्रियते तदा कदाचित् वर्णविकारः भवति। कदा भवति? केचन विशिष्टाः नियमाः सन्ति। तदेव अस्माभिः अस्मिन् प्रकरणे ज्ञायते। कदा वर्णविकारः भवति इति अग्रे अत्सन्धि, हल्सन्धि, विसर्गसन्धि प्रकरणे सर्वं तदेव जानीमः। यदा संहिता अस्ति ततश्च यदा केचन विशिष्टाः नियमाः सन्ति तदा तत्र वर्णानां परिवर्तनं भवति। तदेव सन्धिः इति नाम्ना उच्यते। सन्धिः वर्णकार्यं भवति, न पदकार्यम्। अर्थात् तत्र पदम् अर्थपूर्णं पदद्वयमेव भवेत् इति नियमः नास्ति। सन्धि does not require a meaning. It does not require meaningful words, separate words or padas to happen. पदमध्ये अपि अर्थात् एकमेव पदमस्ति तत्र मध्ये अपि यथासम्भवं सन्धिः भवति। यदा सन्धिः इत्युक्ते वर्णविकारः भवति सः विकारः त्रेधा भवति: आदेशः, आगमः, लोपः। तेषां कः अर्थः इति ज्ञातवन्तः। विद्यमानस्य वर्णस्य स्थाने नूतनवर्णः श्रूयते चेत् सः आदेशः इत्युच्यते। तदा पूर्वतनवर्णः न दृश्यते, तस्य स्थाने नूतनः आगच्छति। तस्य स्थानम् आगत्य नूतनः वर्णः अथवा वर्णसमुदायः आक्रामति। यदा तु पूर्वं विद्यमानाः सर्वे वर्णाः भवन्ति तेषां मध्ये एकः नूतनः वर्णः भवति, सः आगमः इत्युच्यते।
विद्यमानस्य वर्णस्य अदर्शनमात्रे तु लोपः इत्युच्यते। एतानि त्रीणि सन्धिकार्याणि, these are the three things which can happen in any sandhi based on specific कार्य। so सामान्यतः कः आदेशः कः आगमः इत्यादि दृष्ट्वा अस्माभिः सन्धेः नाम दीयते। अपि च संहिता त्रिषु स्थलेषु नित्या भवति। एकपदे रामात् इति एकं सुबन्तं, तत्र प्रकृतिः प्रत्ययः अस्ति, तन्मध्ये संहिता नित्या, अर्थात् सन्धिः नित्यः भवति, करणीयः एव। उपसर्गः धातुः, धातुः तिङन्तरूपेण वा कृदन्तरूपेण वा भवति, तत्र धातुः अस्ति, उपसर्गस्य धातुना सह सम्बन्धे तत्र संहिता नित्यं भवति, सन्धेः अवकाशः अस्ति चेत् करणीयः। एवमेव समासे यत्र सुबन्तद्वयं मिलित्वा समस्तपदं भवति, तत्र पूर्वपदम् अस्ति उत्तरपदम् अस्ति, तयोः मध्ये संहिता नित्या भवति इति अस्माभिः ज्ञातं। तत्र प्रायः बहूनां क्लेशः विद्यते इति मन्ये प्रश्नानाम् आधारेण। कुत्र एकपदं नाम किं, समासः नाम कः, धातूपसर्गौ नाम किं, वाक्यं नाम किम् इत्येव प्रश्नाः बहुधा आसन्। यथा मया उक्तम्, अस्य वर्गस्य किञ्चित् पूर्वभावित्वेन सामान्यव्याकरणस्य ज्ञानम् अपेक्ष्यते। अतः सामान्यतः समासः नाम कः, पदं कीदृशं भवति इत्यादि ज्ञानं भवति इति मत्वा एव अभ्यासे पदानि दत्तानि। तत्र सर्वं न ज्ञायते चेत् चिन्ता नास्ति। तत्र बहुभिः तदपि पृष्टं, कथम् एवं भवति, कः सन्धिः इति चेत् तदेव अस्माभिः अग्रे अधीयते। कथं तत्र वधूर् रम्या इति वधूर् इति कथं भवति इति चेत् तदेव वयम् अग्रे तत्सर्वं जानीमः, अतः तद्विषये चिन्ता मास्तु। एतावता आगमः आदेशः लोपः एतेषाम् अर्थः ज्ञातव्यः, तदेव मुख्यं भवति अग्रे सन्धीनां विषये ज्ञातुं। संहितायाः विषये वयं सन्धिं पठित्वा पुनः एकवारम् आगत्य एतत् पश्यन्ति चेत् प्रायः इतोपि सम्यक् अयम् अंशः अवगतः भवेत्। इदानीं वस्तुतः अस्माभिः किं करणीयं, सन्धिसूत्राणि ज्ञातव्यानि। संहितायाम् इति अधिकारं दत्त्वा पाणिनिः कुत्र कुत्र कीदृशः वर्णविकारः भवति इति सूत्रैः बोधयति। किन्तु ततः पूर्वं सूत्रस्य अर्थः कथं ज्ञातव्यः इति अस्ति। तत्र यथा प्रथमं सूत्रमस्ति लघुसिद्धान्तकौमुद्यामपि अच्सन्धिप्रकरणे, इको यणचि, इकः यण् अचि इत्यस्ति। इक् इत्युक्ते किम्, यण् इत्युक्ते किम्, अच् इत्युक्ते किम् इति वयं ज्ञातवन्तः। सर्वेपि प्रत्याहाराः सन्ति, तत्र के वर्णाः सन्ति इत्यपि ज्ञातम्। किन्तु अचि इति या सप्तमी विभक्तिः श्रूयते, इकः इति या षष्ठी विभक्तिः श्रूयते, तस्याः कः अर्थः? इक् यण् अच्चित्यस्ति, तत्र किं भवति इति वस्तुतः एतावतापि न ज्ञातम्। कथं ज्ञायते इति चेत् तत्र विभक्तीनामपि बहु विशिष्टः अर्थः अस्ति व्याकरणे। तस्याः विभक्तेः अर्थं जानीमः चेदेव विधिसूत्रं कथं कार्यं करोति इति ज्ञातुं शक्नुमः। अतः अद्यतनवर्गे मुख्यानां विभक्तीनाम् अर्थाः अस्माभिः ज्ञायन्ते। सर्वे अर्थाः इति न। अस्मिन् सन्धिप्रकरणे यानि सूत्राणि, तेषाम् अवगमनार्थं यावदपेक्षितं तावत् ज्ञातुम् अद्य प्रयत्नं कुर्मः। तत्र गत प्रकरणे अपि अध्याये यदा सूत्राणाम् अध्ययनं कृतं, तत्र विभक्तिनिर्देशः सर्वत्र क्रियते। किमर्थम् इति चेत् विभक्तीनां विशिष्टः अर्थः भवति। तर्हि काः विभक्तयः विशिष्य विधिसूत्रेषु
कासां विभक्तीनां प्रयोगः क्रियते इति पश्यामः चेत् बहुमुख्यतः चतस्रः विभक्तयः तत्र उपयुज्यन्ते। प्रथमा विभक्तिः, पञ्चमी, षष्ठी, सप्तमी इति। विशिष्य सन्धिसूत्रेषु कदाचित् अन्येषु सूत्रेषु अन्याः विभक्तयः अपि भवन्ति, न भवन्ति इति नोच्यते। सामान्यतः सूत्रेषु, विधिसूत्रेषु, विशिष्य सन्धिसूत्रेषु एतासां विभक्तीनां प्रयोगः भवति। तृतीया विभक्तिः बहु विरलतया एव उपयुज्यते, अतः तस्याः विषये अग्रे हल् सन्धि प्रकरणे जानीमः। मुख्य विभक्ति चतुष्टयं प्रथमा, पञ्चमी, षष्ठी, सप्तमी। यथा इको यणचि इति सूत्रमस्ति चेत् इकः इति षष्ठी, यण् इति प्रथमा, अचि इति सप्तमी। हलो यमां यमि लोपः, हलः इति पञ्चमी, यमाम् इति षष्ठी, यमि इति सप्तमी, लोपः इति प्रथमा। स्तोः श्चुनाश्चुः, स्तोः इति षष्ठी, श्चुः इति प्रथमा, श्चुना इति तृतीया। इत्येवं विभक्तयः ज्ञातव्याः। कथं विभक्तयः ज्ञायन्ते इति पुनः प्रश्नः भवेत्। शब्दरूपाणि ज्ञातव्यानि। By now you should very definitely be familiar with the general शब्दरूपास्. बहु विशिष्टाः शब्दाः ज्ञातव्याः इति न, किन्तु अचि, यमि, विशिष्य हलन्तशब्दाः, तत्र अचि, यमि, खरि इत्यादि सर्वे शब्दाः सप्तम्यन्ताः। एवं स्तोः इत्यस्ति गुरोः इतिवत्, अथवा हरेः इतिवत् यत्र अस्ति तथा। यमाम्, आम् इत्यस्ति चेत् षष्ठी विभक्तौ बहुवचनम्। इत्येवं सामान्यज्ञानं विभक्तीनां भवेदेव। तन्नास्ति चेत् कृपया शब्दपारायणं कुर्वन्तु। तत्र शब्दज्ञानं विना अत्र व्याकरणशास्त्रे किमपि न भवति। एकत्र तु शब्दज्ञाने अपि सन्देहः भवति। यथा हलः इत्यस्ति, वस्तुतः हलः इत्यत्र पश्यामः चेत् तत्र हल्, हलौ, हलः इति प्रथमा विभक्तौ बहुवचनमस्ति, पञ्चमी विभक्तौ एकवचनमस्ति, षष्ठी विभक्तौ एकवचनमस्ति। सर्वत्र हलः इत्येव रूपं भवति। अतः तत्र सन्देहस्य आस्पदमस्ति। तदा तु व्याख्यानं दृष्ट्वा एव अस्माभिः ज्ञातव्यं। किन्तु तावद्वा पञ्चमी अथवा षष्ठी अस्ति, अथवा कदाचित् प्रथमा स्यात् इत्येवं तावद्वा अस्माभिः ज्ञातव्यमेव। यत्र सन्देहः अस्ति तत्र व्याख्यानं दृष्ट्वा का विभक्तिः इति ज्ञातव्यं। विभक्तिः ज्ञायते चेत् विभक्त्याः कः अर्थः इत्यपि अस्माभिः ज्ञातव्यं भवति। इदानीं तर्हि एतासां मुख्यविभक्तीनां कः अर्थः इति पश्यामः। प्रथमा विभक्तिः यत्र भवति तत्र कार्यम् अथवा विधेयः अथवा विधीयमानं, whatever you call the operative aspect of the sutra. सूत्रेण किं विधीयते, what exactly is the sutra telling will happen. यथा सामान्य भाषायामपि अयमेव अर्थः। यथा वृक्षः इति वदामः चेत् वृक्षः अस्ति इति, that is the key part of the sentence. So व्याकरणे अपि प्रथमा विभक्तौ यदुच्यते तदेव कार्यं क्रियते। तस्यैव विधेयः इत्यपि नाम भवति, विधीयमानम् इत्यपि तदेव। तच्च प्रायेण चतुर्विधं भवति। आदेशः, यथा उक्तं पूर्वं यत् सन्धिकार्यम् इत्युक्तं तदेव कार्यं, सन्धिकार्यं। सन्धिषु यत् कार्यं क्रियते इति कार्यं, that which is done. What exactly are you doing using the sutra? That is the karya. आदेशः, अस्तेः भूः इत्युच्यते, भूः इति प्रथमा विभक्तिः। इकः यण् अचि, यण् इति प्रथमा। वृद्धिः एचि, वृद्धिः इति प्रथमा।
इत्यदादीनाम् अह अह इति प्रथमा। अत्र यद्यत् प्रथमा विभक्तौ अस्ति सः अस्य सूत्रस्य कार्यं सः आदेशरूपः अस्ति। एवम् आगमः चेत् सोऽपि प्रथमा विभक्त्या एव निर्दिश्यते। इदितः नुम् धातोः नुम् इति प्रथमा। आट् अजादीनाम् आट् इति प्रथमा। अनेन सूत्रेण किं विधीयते? आट् विधीयते। तावत् ज्ञातव्यम्। आट् इत्युक्ते किम् इति अग्रिम सोपानम्। इदानीं तु एकं किमपि सूत्रं दृश्यते चेत् प्रथमं किं द्रष्टव्यम्? अत्र प्रथमा विभक्तौ किमस्ति? एतत् सूत्रं किं करोति इति चेत् यण् करोति, यणं करोति। तत् यण् किं? सः आदेशः इति अग्रिमम्। So the first factor to identify in a sutra is what is the sutra doing? What is the word which is given in prathama vibhakti? So gnoho kuk tuk shari ityatra kuk tuk iti prathama vibhakti. Tarhi anena sutrena kim vidhiyate? Kuk tuk vidhiyate. Tat kim va bhavatu? Tad vidhiyate iti janimaha. लोपः लोपः इत्यत्र तु सामान्यतः लोपः इति पदमेव उपयुज्यते। लोपो व्योर्वलि तस्य लोपः। अनेन सूत्रेण किं विधीयते? लोपः विधीयते। प्रत्ययः अपि प्रथमा विभक्तौ एव निर्दिश्यते। यथा कुप् तिज् किद्भ्यः सन् प्रत्ययः भवति। वर्तमाने लट् प्रत्ययः भवति। कर्मणि द्वितीया प्रत्ययः भवति। अतः प्रत्यय विधानम् अपि तत्र प्रथमा विभक्त्या एव दीयते। प्रत्ययस्य अभिज्ञानं तु सरलं। प्रत्ययाधिकारः अस्ति। So what is a pratyaya? We can easily know because it is in that adhikara. तृतीय चतुर्थ पंचमाध्यायेषु यद्दीयते सः प्रत्ययः। लोपः तु साक्षात् लोपशब्देन एव दीयते। अन्यदपि पदत्रयम् अस्ति। लुक् श्लू लुप् इति। एवं विशिष्टशब्देन लोपः विधीयते। आदेशः आगमः एतयोः अभिज्ञानं तत्र आगमस्य किञ्चित् किम् अभिज्ञानम् अस्ति। तत्र वयं यदा आगमसन्धिं प्रविशामः तदा जानीमः तित् मित् कित् इति त्रेधा आगमः अस्ति। आगमेषु सामान्यतः त्रयः वर्णाः इत् संज्ञारूपेण निर्दिष्टाः भवन्ति। एषः यथा मकारः अस्ति अथवा टकारः अस्ति अथवा ककारः। टित् कित् मित् इति व्यवहारं कुर्मः। अतः तान् वर्णान् दृष्ट्वा अयम् आगमः इति ऊहः कर्तुं शक्यते। एवं तद्भिन्नः सर्वोऽपि आदेशः भवति। So the majority of karyas in Vyakarana are adeshas. Okay. So there are identifying factors for the three. Pratyayah pratyayadhikare asti ityatah jnayate. लोपः साक्षात् शब्देन ज्ञायते। आगमाः सामान्यतः तत्र ये इत्संज्ञकवर्णाः तैः ज्ञायन्ते। तद्भिन्नाः सर्वे आदेशाः भवन्ति इति सामान्यनियमः। तत्र कदाचित् सन्देहः अस्ति चेत् पुनः तत्र ग्रन्थं दृष्ट्वा वयं ज्ञातुं शक्नुमः कः आदेशः कः आगमः इति। कदाचिदेव सन्देहः। यदा वयं सूत्राणां परिचयं प्राप्नुमः तत्र सामान्यतः ज्ञायते कः आगमः कः न आगमः इति। एवञ्च प्रथमा विभक्तौ सूत्रेण यन्निर्दिश्यते तदेव कार्यं भवति अथवा विधीयमानं भवति। स एव प्रश्नः केनचित् पृष्टः अस्ति इति मन्ये। कथं ज्ञायते इति मया उत्तरं दत्तं। ज्ञायते सूत्रं दृष्ट्वा सूत्रस्य संख्यां दृष्ट्वा अपि तत् ज्ञायते। तर्हि इदानीं कार्यं किं भवति इति ज्ञातं। कुत्र भवति? You have identified what to do. The next is to fix the position.
कुत्र इदं कार्यं करणीयम् आगमः चेत् कस्य योजनं करणीयं to what do you add or what do you replace or what do you delete. So you need a placement for the karya. कार्यं कुत्र करणीयम् इति स्थानं ज्ञातव्यम्. तत् स्थानं बोध्यते षष्ठी विभक्त्या. षष्ठी विभक्तिः स्थानी स्थानिनं बोधयति इति वदामः. इदं कार्यमस्ति आदेशः आगमः लोपः प्रत्ययः मया अधुना नोच्यते यतोहि वयं सन्धिप्रकरणे स्मः. आदेशः आगमः लोपः इति कार्यं भवति. कुत्र भवति इति स्थानी स्थानम् अस्य अस्ति इति स्थानी इत्युच्यते. So that varna, that which is the placeholder for the karya, तदेव स्थानी इत्युच्यते. स्थानिनः निर्देशः सूत्रेषु षष्ठी विभक्त्या क्रियते. यथा इको एणचि इत्यस्ति. अनेन सूत्रेण किं क्रियते? यण् इति आदेशः क्रियते. कुत्र भवति यण् आदेशः इति चेत् इकः स्थाने इकः स्थाने यण् आदेशः भवति. So in the position of ik you get yan. That is what the sutra tells. Ikah sthane yan adeshah bhavati. Tatra ik iti sthani yan iti adeshah. Tasya lopah. Idam sutramapi purvam drishtam. It samya halantyam ityanena it samyam datva tasya lopah. Tatra kim karyam? अत्र लोपः इति कार्यं. कस्य लोपः भवति? इतः. इतः it संज्ञकस्य स्थाने लोपः भवति. So whatever has it samya, that is the position for deletion. तस्य लोपः भवति इत्येव. it संज्ञकस्य लोपः इत्येव अर्थः. स्थाने इति सामान्यं सर्वत्र अस्ति. So the position for deletion is the षष्ठी vibhakti. Iditaha num dhatoh iti sutram asti. Tatra num iti agamaha. Nakarasya agamaha num iti shabdena diyate. Kutra bhavati iti chet iditaha dhatoh. Yaha dhatuhu idit asti. Idit यथा उदित तथा इदित अग्रे जानीमः. किन्तु इदितः धातोः स्थाने नुम् आगमः भवति. So to an idit dhatu you have to add a num. एवञ्च कार्यं ज्ञातं. कार्यं कस्य स्थाने भवति इति षष्ठी विभक्त्या ज्ञायते. स्थानं प्रसङ्गः इति उच्यते. यथा नदी इत्यत्र ईकारस्य उच्चारण प्रसंगः अस्ति तदा अस्माभिः नद्यस्ति इत्यत्र ईकारस्य स्थाने यकारस्य उच्चारणम् इति यदा उच्यते स्थानम् इस् नाट् अ फिजिकल प्लेस. यतोहि इकारः कुत्र अस्ति? सामान्यतः वयं किं चिन्तयामः? इदानीम् अत्र किमपि वस्तु अस्ति, तस्य स्थाने अन्यद् वस्तु स्थापयामि इति चेत् तत्र वस्तुतः किमपि स्थानं भवेत्. वर्णानां तु तथा न. इकारस्य किं स्थानम्? अत्र इदं स्थानं वर्णोत्पत्ति स्थानं न. कृपया तत्र भ्रमः मास्तु. The sthana we are talking about here is not the place of origin. This is just a position. But the letter does not have a physical position. कुत्र अस्ति इकारः इति चेत् वयम् इकारं द्रष्टुं न शक्नुमः. इदानीं यथा मम हस्तः अस्ति, हस्ते किमपि वस्तु अस्ति, अस्य स्थाने अन्यत् स्थापयतु इति चेत् स्थानम् अत्र अस्ति, इदं वस्तु निष्कास्य अन्यद् वस्तु स्थापयितुं शक्यते. किन्तु वर्णानां विषये तथा न. वर्णः कुत्रापि नास्ति, न दृश्यते. नद्यस्ति इत्यत्र वस्तुतः इकारः नास्ति. तर्हि स्थाने इत्युक्ते इकारस्य उच्चारण प्रसंगे, when there is a prospect of saying the ikara
दी इत्यत्र ईकारस्य उच्चारणं करणीयं तस्मिन् प्रसंगे अस्माभिः यकारस्य उच्चारणं क्रियते नद्यस्ति इति स्थानं प्रसंगः इति व्याकरणशास्त्रे उच्यते स्थानम् अस्य अस्ति इति स्थानी so that letter or group of letters which had a position earlier is called as sthani. Sthani is the one which is replaced by the adesha or which is deleted or to which you are adding the agama. The position is called sthani. Tatra sthani, sthanin iti nakaranta shabdah. Sthanam nimittam ityapi vaktum shaknumaha va iti chet na. Definitely not, because sthani is completely different from nimitta. So we will come to nimitta just in a short while. So punaha vadami punaha kenachit prishtam षष्ठी विभक्तिः वा पंचमी विभक्तिः वा इति कथं ज्ञायते पुस्तकं दृष्ट्वा व्याख्यानं दृष्ट्वा एव ज्ञायते प्रसंगं दृष्ट्वा ज्ञायते. As you move further in your studies, looking at the prasanga, you will be able to guess. But आरंभिकस्तरे तु तत्र व्याख्यानस्य आधारेण एव ज्ञातव्यम्. इकः इति पंचमी वा षष्ठी वा इति तु अन्यथा न ज्ञायत एव. प्रथमा कार्यं बोधयति षष्ठी स्थानिनं बोधयति. कः अर्थः उत्पन्नः? इकः स्थाने यण् आदेशः भवति. कदा भवति इति अग्रिमः प्रश्नः. सर्वदा तु न भवति. केवलं नदी इत्यस्ति चेत् तत्र ईकारस्य स्थाने यण् न भवति. नदी प्रवहति इति वदामि चेत् तत्र ईकारस्य स्थाने यण् न भवति. तर्हि कदा भवति इत्यत्र किञ्चित् निमित्तम् अपेक्ष्यते. सो निमित्तं कंडीशन. कदा इदं कार्यं भवति? स्थानी ज्ञातम् आदेशः अपि ज्ञातः. कदा भवति इति चेत् तत् the conditions for this operation they are defined by निमित्तं. निमित्तम् इत्युक्ते साक्षात् तत्र कार्ये भागं न वहति, केवलं तस्य उपस्थितौ कार्यं भवति इति सामान्यः अर्थः. सो निमित्तम् is the condition for a कार्य to happen. निमित्तस्य निर्देशः विभक्तिद्वयेन कर्तुं शक्यते. पंचमी विभक्तिः अथवा सप्तमी विभक्तिः. तत्र क्षम्यताम्, एकः अंशः मया विस्मृतः. तत्र षष्ठी विभक्तिः स्थानी इत्युक्ते सर्वत्र षष्ठी विभक्तिः स्थानिनमेव बोधयति इत्यर्थः न. तत्र स्थानषष्ठी अवयवषष्ठी इति भेदद्वयम् अस्ति, बट दैट इज माइनर, नॉट फॉर नौ. अवयवषष्ठ्याः विषये अग्रे जानीमः. इदानीं तु षष्ठी इत्युक्ते स्थानी इति जानीमः चेत् अलम्, किन्तु सः अंशः अस्ति इति ज्ञातव्यम्. सप्तमी विभक्तिः परनिमित्तं बोधयति. कः अर्थः? इदानीं कार्यम् अस्ति, स्थानी अस्ति, स्थानिनः अनन्तरं किमपि निमित्तम् अपेक्ष्यते चेत्, यत्र कार्यस्य करणार्थं स्थानिनः अनन्तरं कस्यापि सत्वम् अपेक्ष्यते. If this karya expects something to be present immediately after the sthani, tada tat nimittam saptami vibhaktya bodhyate. यथा इकः स्थाने यण् आदेशः भवति. कदा भवति इति चेत् अचि इत्युच्यते. अचि परे, इकः स्थाने अचि परे यण् आदेशः भवति. अचि परे इत्युक्ते किम्? सः अच् इति
यः स्थानी विद्यते तस्मात् परः अस्ति. So the saptami vibhakti means that condition should be placed immediately after the sthani. Sthaninaha avyavahita paraha. Vyavahitam nama separated. You cannot have an ach separated from the sthani. The ach has to be immediately after the sthani. Udaharanartham tatra नदी शब्दः अस्ति. नदी अत्र ईकारः अस्ति. ईकारः इक् वर्णः अस्ति. नदी वहति इति वदामः. वहति इति वदामः चेत् अत्र अन्ते इकारः अस्ति अथवा अत्र वकारात् अनन्तरम् अकारः अस्ति. So the ach varna is after the sthani. Sthaninah parah asti kintu madhye vakarah asti. There is a vakara which is separating the ach from the ik. The saptami vibhakti says tatra vyavadhanam na bhavet. Avyavahita parah. Ik varnat झटिति अनन्तरम् अच्वर्णः अस्ति चेत् इकः स्थाने यण् आदेशः भवति. अयमेव सप्तमी विभक्तेः अर्थः. परनिमित्तम् इत्युच्यते अव्यवहितपरः. मध्ये अन्यः कोऽपि वर्णः न भवेत्. इक् वर्णः झटिति अच्वर्णः. यथा नदी अस्ति इत्यत्र ईकारः झटिति अच् अस्ति चेत् ईकारस्य स्थाने यण् आदेशः भवति इति सूत्रस्य अर्थः. एवञ्च त्रिभिः पदैः सूत्रस्य सम्पूर्णः अर्थः ज्ञातः. किमुच्यते इको एणचि इति सूत्रेण? यदि इक् वर्णात् अव्यवहितपरः अच् वर्णः अस्ति तदा इकः स्थाने यण् आदेशः भवति इति इको एणचि. अन्यत् किमपि पदं न उपयुक्तं पाणिनिना. केवलं विभक्त्याधारेण किं भवेत्. So what is the formula for this sandhi? Ik plus ach इत्यस्ति चेत् इकः स्थाने यण् भवति. The ik is replaced by यण् इत्यर्थः अत्र ज्ञायते. अत्रापि सप्तमी विभक्तेः अन्ये केचन अर्थाः सन्ति. तत्तु अग्रे यथा गच्छामः तदा ज्ञायते. मुख्यः अर्थः विशिष्य सन्धिप्रकरणे अपेक्षितः अर्थः अयमेव. परनिमित्तम्. निमित्तम्, it is a condition for the operation and it is para, occurring after the sthani, and also when I say para, avyavahita paraha, immediately after the sthani. अव्यवहित परः इत्युक्ते साक्षात् परः, मध्ये अन्यः कोऽपि वर्णः नास्ति इत्यर्थः. तर्हि पञ्चमी विभक्तिः किं बोधयति? सप्तमी विभक्तेः अपरम् उदाहरणम् अपि अस्ति. झलां झष् झषि इति एकं सूत्रम्. किमुच्यते? झलां झष् झषि. अत्र झष् इति प्रथमा विभक्तिः. तर्हि झष् इति आदेशः भवति. कस्य स्थाने भवति? झलां इति षष्ठी बहुवचनम्. अतः झष् इति आदेशः झलां स्थाने भवति. कदा भवति? झषि परे. झल् वर्णाद् अनन्तरं झष् वर्णः अस्ति चेत् झलां स्थाने झष् भवति. सो झलां स्थाने झषि परे झष् आदेशः भवति इति अर्थः. अस्य उदाहरणानि सर्वाणि अग्रे ज्ञायन्ते. चिन्ता मास्तु. Don't worry about these. Concentrate only on the vibhaktis and how to derive the meaning from the vibhakti.
पंचमी विभक्तिः तु पूर्वनिमित्तं बोधयति। अर्थात् कार्यं स्थानी स्थानिनः पूर्वं यन्निमित्तं भवेत्। केषुचित् कार्येषु परनिमित्तम् अपेक्ष्यते, केषुचित् कार्येषु पूर्वनिमित्तम् अपेक्ष्यते. So some operations happen when the sthani is followed by a particular condition. Some happen when the sthani is preceded by a particular condition. So that preceding nimitta अव्यवहित पूर्वं यन्निमित्तं तत् पंचमी विभक्त्या बोध्यते। अतएव पूर्वनिमित्तम् इति व्यवहारः अस्ति। उदाहरणार्थं युष्मदस्मद्भ्यां भ्यसः भ्यम् इति सूत्रमस्ति। भ्यसः इति षष्ठी, भ्यम् इति प्रथमा। तर्हि किं भवति? भ्यम् इति आदेशः भवति। कस्य स्थाने? भ्यस् इति यः प्रत्ययः तस्य स्थाने भ्यसः स्थाने भ्यम् भवति। कदा भवति इति चेत् युष्मदस्मद्भ्याम् इति पंचमी विभक्तिः उपयुक्ता। तर्हि युष्मद् अस्मद् इति कुत्र भवेत्? भ्यसः अनन्तरं न, अपि तु पूर्वम्। So if bhyas is preceded by युष्मद् or अस्मद्, अतएव इदं सूत्रं युष्मद् शब्दस्य अस्मद् शब्दस्य चतुर्थी विभक्तौ उपयुज्यते। मह्यम् आवाभ्याम् अस्मभ्यम्, तुभ्यं युवाभ्यां युष्मभ्यम्। तत्र भ्यम् इति श्रूयते। सामान्यतः शब्दानां भ्यः इति श्रूयते। रामेभ्यः, रमाभ्यः, हरिभ्यः, गुरुभ्यः। एतयोः शब्दयोः विषये तु भ्यम् इति भवति। भ्यस् इत्यस्य स्थाने भ्यम् इति आदेशः भवति। कदा भवति? युष्मदस्मद्भ्यां परः अस्ति चेत्, if the bhyas is preceded by युष्मद् or अस्मद्। अतएव युष्मदस्मद्भ्याम् इति पंचमी विभक्तौ अस्ति। युष्मदस्मद्भ्यां परस्य भ्यसः स्थाने, the bhyas which is following युष्मद् and अस्मद्। सप्तमी विभक्तौ किं वदामः? अचि परे इकः यण् भवति। पंचमी विभक्तिः अस्ति चेत् युष्मदस्मद्भ्यां परस्य भ्यसः स्थाने भ्यम् इति आदेशः भवति। एवमेव अतो भिस ऐस् इति सूत्रमस्ति। ऐस् आदेशः भवति। कस्य भवति? भिसः। भिस् इति कश्चित् प्रत्ययः, तस्य स्थाने ऐस् भवति। कदा भवति? अतः। अत् इत्युक्ते ह्रस्वाकारः, तस्मात् परस्य। So if there is an anga ending in hrasva akara, tasmat parasya bhisaha ais bhavati. So atah parasya bhisaha sthane ais adeshaha bhavati. Rama ityasti chet ramaihi, gaja gajaihi, sarva sarvaihi. Anyatra tu haribhihi, gurubhihi, ramabhihi, bhisi भिस् इति प्रत्ययः भिः इति श्रूयते। ह्रस्वाकारः अस्ति चेत् तत्र ऐस् आदेशः भवति। सः कुत्र भवेत्? भिस् इत्यस्मात् पूर्वं भवेत्। अतएव पूर्वनिमित्तम् इत्युच्यते। एवञ्च षष्ठ्याः स्थाने प्रथमा भवति। So everywhere the equation is in position of षष्ठी we do प्रथमा। कदा इति चेत् कदाचित् पूर्वनिमित्तं भवति, कदाचित् परनिमित्तं भवति, कदाचित् उभयं भवति। केषुचित् सन्धिषु पूर्वम् एषः भवेत्, अपरम् एषः भवेत्, तदा एव सन्धिः इत्यपि वक्तुं शक्यते। अतः व्याकरणस्य स्टैण्डर्ड् फार्मुला इति उच्यते चेत् अयं स्थानी अस्ति, तत्र कार्यं क्रियते। स्थानी षष्ठी विभक्त्या निर्दिश्यते, कार्यं प्रथमा विभक्त्या निर्दिश्यते। स्थानिनः
अनन्तरं यत् निमित्तं भवेत् तन्निमित्तं सप्तमी विभक्त्या निर्दिश्यते परनिमित्तम् इत्युच्यते। यत्तु पूर्वं भवेत् तत् पंचमी विभक्त्या बोध्यते पूर्वनिमित्तम् इत्युच्यते। इदमेव वस्तुतः वयम् इदानीं चित्रादिकं लिखित्वा दर्शयामः, किन्तु वस्तुतः यदा व्याख्यानादिकं पठामः तत्र एवं चित्रं न भवति। तैः तु पदैरेव उच्यते। किमुच्यते? पंचम्याः परस्य, पंचमी विभक्तौ यदस्ति, यथा युष्मदस्मद्भ्यां परस्य, अतः परस्य। षष्ठी विभक्तेः स्थाने, इकः स्थाने, भ्यसः स्थाने, भिसः स्थाने। सप्तम्यां, सप्तमी विभक्तौ परे, अचि परे, झषि परे प्रथमा विभक्तिः भवति, which means in the sutra whichever vibhakti you have, you can create a sentence in this format. Just put the panchami word here, shashti vibhakti padam atra, saptamyanta padam atra, prathamanta padam atra yojayamah chet yad vakyam labhyate tadeva vakyam sutrarthah bhavati. तदेव व्याख्यानेषु कुत्रापि व्याकरणग्रन्थेषु पठन्ति चेत् अनेन क्रमेण एव तत्र अर्थः दीयते। अतः अस्य अभ्यासः करणीयः। अस्माकम् अवगमनार्थम् एवं फार्मुला रूपेण लेखितुं शक्यते, किन्तु पदैः तस्य वाक्यनिर्माणं कथम् इत्यपि ज्ञातव्यम्। यत्र कुत्रापि विभक्तिं परिवर्तयन्ति चेत् सम्पूर्णः अर्थः भिद्यते। You cannot change any vibhakti in Vyakarana. You cannot change these words also. If you change parasya to pare, the meaning totally changes. Okay. अतः या या विभक्तिः यथा भवति तथैव भवेत्, तदर्थम् अभ्यासः अस्माभिः करणीयः भवति। इदानीं कथं ज्ञायन्ते एते अर्थाः इति प्रश्नः स्यात्। षष्ठी कार्यं तु सामान्यं भवति, यतोहि लोके अपि वृक्षः इत्युक्ते वृक्षः अस्ति, भवति इत्यादि तस्य क्रियापदेन योजनं कर्तुं शक्यते। किन्तु एते अर्थाः कथं ज्ञायन्ते इति चेत् तदर्थमेव परिभाषा सूत्राणि सन्ति। अस्माभिः आदौ अधीतं, न विस्मृतम् इति भावयामि। यदि विस्मृतं तर्हि कृपया गत्वा पठन्तु। संज्ञा च परिभाषा च विधिर्नियम एव च अतिदेशोऽधिकारश्च षड्विधं सूत्रमुच्यते। तत्र परिभाषा सूत्रं नाम किम्? यत्र सूत्रम् अवगन्तुं, सूत्रस्य अर्थं ज्ञातुं यानि सूत्राणि साहाय्यं कुर्वन्ति तानि परिभाषा सूत्राणि इत्युच्यन्ते। अत्रापि सूत्रेषु अस्याः विभक्तेः अयम् अर्थः इति बोधयितुं परिभाषा सूत्राणि सन्ति। त्रीणि सूत्राणि, षष्ठी स्थाने योगा, तस्मिन्निति निर्दिष्टे पूर्वस्य, तस्मादित्युत्तरस्य इति त्रीणि सूत्राणि लघुसिद्धान्तकौमुद्यां सन्ति, अग्रे सन्ति। They are scattered in different places in the लघुकौमुदी। अर्थं ज्ञातुम् अत्र एकत्रैव पठामः चेत् सरलं भवति इत्यतः मया अत्रैव पाठितम्। अर्थः स एव, यः मया तत्र बोधितः स एव अर्थः। षष्ठी स्थाने योगा, षष्ठी स्थाने योगा बोध्या। षष्ठी विभक्तिः स्थानेन सह सम्बन्धं बोधयति। कीदृशी षष्ठी इत्यत्र अनिर्धारित सम्बन्ध विशेष इत्यस्ति। तत्पदम् अन्यः कोऽपि अर्थः नास्ति चेत्, यथा मया उक्तं, कदाचित् षष्ठी विभक्तेः सामान्य सम्बन्धरूपः अर्थः, अवयव अवयविरूपभाव सम्बन्धरूपः अर्थः भवति, सः अर्थः यत्र नास्ति इत्युच्यते। तत्तु इदानीं तद्विषये अधिकं चिन्तनीयं नास्ति। Don't worry about that. षष्ठी स्थाने yoga simply tells that षष्ठी vibhakti indicates the sthani.
तस्मिन् इति निर्दिष्टे पूर्वस्य, तस्मिन् इति सप्तमी विभक्तिः, सप्तमी निर्देशेन विधीयमानं कार्यं, यत्र सप्तमी विभक्तौ किमपि उक्त्वा कार्यं दीयते वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्। किमुच्यते सूत्रेण? सप्तमी विभक्तौ किमपि निर्दिष्टम् अस्ति चेत्, यथा अचि इति सप्तमी विभक्तिम् उक्त्वा यत् कार्यम् उच्यते कस्य स्थाने भवति? पूर्वस्य. So the position is before the saptami, which means the saptami is after the sthani. सूत्रेण पूर्वस्य इति षष्ठी अस्ति, पूर्वस्य स्थाने कार्यं भवति. So the ik which is immediately before an ach will get the karya. अतएव सप्तमी विभक्तिः स्थानिनः अनन्तरं भवति, वर्णान्तरेण अव्यवहित, तयोः मध्ये अन्यः कोऽपि वर्णः न भवति इत्यर्थः. सो सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्. तस्मात् इति उत्तरस्य, तस्मात् इति पंचमी विभक्तिः, पंचमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य बोध्यम्. अतः युष्मदस्मद्भ्याम् इत्यस्ति चेत् युष्मदस्मद्भ्यां परस्य, युष्मद् शब्दः अस्ति, तस्मात् झटिति अनन्तरं यः भ्यस् प्रत्ययः अस्ति तस्य भ्यं भवति इत्यर्थः. एवञ्च एताभिः तिसृभिः परिभाषाभिः विभक्तीनाम् अर्थः दीयते. तेषाम् अर्थः अस्माभिः पूर्वमेव ज्ञातः. इदं सूत्रं भवति. षष्ठी विभक्तिः स्थानिनं बोधयति इति ज्ञातुं षष्ठी स्थाने योगा इति सूत्रम् अस्ति. एवमेव सप्तमी विभक्तेः अर्थं बोधयितुं तस्मिन् इति निर्दिष्टे पूर्वस्य, पंचमी विभक्तेः अर्थं बोधयितुं तस्मादित्युत्तरस्य इति सूत्रत्रयं विद्यते. इदानीम् एकः अभ्यासः अस्ति, पूर्वमेव वदामि. अत्र विभक्तीनां विषये एव चिन्तनं करणीयम्. तत् सूत्रं किं वदति, सूत्रे विद्यमानानां पदानां कः अर्थः, तस्य किम् उदाहरणम् इति कोऽपि प्रश्नः न करणीयः. यतोहि सूत्रस्य पूर्णः अर्थः इदानीं न ज्ञायते. We are still stepping into understanding of sutras. Please concentrate only on identifying the vibhaktis and placing them properly. What does the sutra actually mean? We will understand as we move ahead. इदानीमेव पूर्णः अर्थः, तस्य उदाहरणम् इत्यादि न ज्ञायते. All you have to do is to convert that sutra into a formula and a sentence. किं ज्ञातव्यं? विभक्तिम् अभिज्ञाय अर्थानुगुणं चित्ररूपेण, चित्रम् इत्युक्ते अत्र मया प्रदर्श्यते, वाक्यरूपेण च लेखनीयम्. अर्थात् नपुंसकात् जश्शसोः शिः इत्यस्ति. नपुंसकात् इति का विभक्तिः? पंचमी विभक्तिः. जश्शसोः इति षष्ठी विभक्तिः. शिः इति प्रथमा विभक्तिः. पंचमी, षष्ठी, प्रथमा. कः अर्थः? शिः भवति, शिः इति प्रथमा. कदा, कस्य स्थाने भवति? षष्ठी. जश्शसोः स्थाने शिः भवति. कदा भवति? नपुंसकात् परयोः, परस्य परयोः परेषाम्. You have to modify the vachana. Okay, so जश्शसोः इति द्विवचनम्, अतः परयोः जश्शसोः इत्युच्यते. यदि न ज्ञायते तर्हि परस्य इत्यपि वक्तुम् अर्हन्ति, चिन्ता मास्तु. नपुंसकात् परयोः जश्शसोः स्थाने शिः भवति इति सूत्रार्थः. कथं चित्ररूपेण दर्शनं? जश्शसोः इति षष्ठी,
शिहि इति प्रथमा, जश्यसोः पूर्वं नपुंसकात्. All this colors and all is purely a slide. If you are writing, you can just write it very simply. So napumsakat iti panchami asti, so you have to put it before the sthani. So napumsakat plus shashti jashasoho is shashti. Tatra, just put an arrow from the sthani or to the sthani, up or down, it does not matter. Shihi bhavati. This is all you have to write. So napumsaka plus just shas will give shi ityarthaha. Kim vastutah jas kim shas kim shihi kim iti na prichantu tat navagamyate avagantavyam iti apeksha nasti. You don't have to understand that. All you have to understand is the vibhakti and the placement according to the vibhakti. Punah punah uchyate. यतोहि अहम् एतावद्वारं वदामि चेदपि तदेव पृच्छन्ति इत्यपि ज्ञायते. कृपया अभ्यासस्य किम् उद्देश्यम् इति विज्ञाय तत्र प्रयत्नं कुर्वन्तु. यदि कैश्चित् पूर्वमेव किञ्चित् अधीतं तर्हि द्रष्टुम् अर्हन्ति. नो चेत् एतावदेव ज्ञातव्यम्. स्थानी स्थानिनः आदेशः इति करणीयम्. यत् निमित्तमस्ति पूर्वं भवेद्वा परं भवेद्वा इति वक्तव्यं. तावदेव अपेक्ष्यते, अन्यत् किमपि नापेक्ष्यते. अत्र अन्यदेकम् उदाहरणं दर्शयामि. हलः यमां यमि लोपः इत्यस्ति. अत्र हलः इति पञ्चमी, यमाम् इति षष्ठी, यमि इति सप्तमी, लोपः इति प्रथमा. यमां स्थाने लोपः भवति. कदा भवति? हलः परेषां, यमां स्थाने यमि परे. एतत् सर्वं मया अत्र दर्शितं. You just have to do a fill in the blanks. पञ्चमी किमस्ति? हलः. So हलः परस्य. षष्ठी यमां स्थाने. सप्तमी यमि परे. लोपः भवति. It is a pure fill in the blanks. हलः परस्य. परस्य इति परेषाम् इति मया कृतं. तत् न कुर्वन्ति चेदपि चिन्ता नास्ति. हलः परस्य यमां स्थाने यमि परे लोपः भवति. तर्हि चित्रं कथं लेखनीयम्? अत्र यथा अस्ति. हलः पञ्चमी विभक्तिः अत्र भवेत्. षष्ठी विभक्तिः स्थानी यमाम्. सप्तमी विभक्तिः यमि. प्रथमा विभक्तिः लोपः. तावदेव. So लोपः इति यमाम् इत्यस्य एव लोपः इति भवेत्. That is the key point. You cannot put the lopa on yami or on हलः. यमां लोपः भवति. कदा भवति? पूर्वं हल् भवेत्, अग्रे यम् भवेत् इति सूत्रस्य अर्थः. तदेव तत्रापि निर्दिष्टम्. So हलः यमां यमि लोपः. हलः परेषां यमां स्थाने यमि परे लोपः भवति इति वाक्यम्. एवमेव सर्वेषां प्रश्नानाम् एकं चित्रम्, एकं वाक्यं लेखनीयम्. तत्र यथा पृच्छन्ति तत्र षष्ठी प्रथमा कथं जानीमः? मया एव दत्तं. वस्तुतः कथं ज्ञायते? सूत्रमस्ति चेत् तत्र व्याख्यानं पश्यन्ति चेत् तत्र दीयते. तत्र जालस्थाने if you go to ashtadhyayi.com तत्र स्पष्टमेव पृथगेव विभक्तीनां निर्देशः अस्ति. हलो यमां यमि लोपः इति सूत्रं पश्यन्ति चेत् हलः इति पञ्चमी एकवचनं, यमाम् इति षष्ठी बहुवचनं, यमि सप्तमी एकवचनं,
लोपः प्रथमा एकवचनं सर्वमस्ति सूत्रं ज्ञायते चेत् अत्र गत्वा का विभक्तिः इति ज्ञातुम् अर्हन्ति मया तु इदानीं यत्र सन्देहस्य अवकाशः तत्रैव विभक्तिनिर्देशः कृतः यतोहि इणः इत्युक्ते पञ्चमी वा षष्ठी वा प्रथमा वा इति सन्देहः स्यात् तदर्थं तत्र दत्तम् अन्यत्र न दत्तं सस्य इत्युक्ते सर्वेपि वदेयुः षष्ठी इति सन्देहः नास्ति अनुनासिके इत्युक्ते सप्तमी एव अनुनासिकः प्रथमा एव यत्र सन्देहः नास्ति तत्र मया न दत्तं सन्देहस्य अवकाशः यत्र अस्ति तत्र विभक्तिः अपि मया निर्दिष्टा अस्ति तदाधारेण एकं वाक्यम् एकं चित्रं लेखनीयम् अत्र अद्यतनवर्गः समाप्तः प्रश्नाः सन्ति चेत् वदामि जस्ट अ मोमेंट कः समयः 7:29 सो मङ्गलं करोमि ततः प्रश्नाः सन्ति चेत् केषाञ्चित् प्रश्नानाम् उत्तरं ददामि अन्ये येषां कार्यान्तरमस्ति गन्तुमर्हन्ति येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् शुक्रवासरे वर्गः अस्ति वा इति प्रश्नः अस्ति वर्गः अस्ति तद्दिने प्रायः दीपावल्याः पूर्वदिनम् इति मन्ये अतः ये शक्नुवन्ति आगच्छन्तु नो चेत् मुद्रणं तु भवति यतोहि अस्माभिः पूर्वमेव बहु मन्दगत्या एव गच्छन्तः स्मः मया यत् पूर्वं चिन्तितं 5 मासेषु समापनीयम् इति तद्दृष्ट्या तु अत्यन्तं मन्दा एव अस्ति गतिः अतः वर्गं कुर्मः कृपया ये न शक्नुवन्ति ते मुद्रणं पश्यन्तु अनन्तरं सन्देहः अस्ति चेत् अहं निश्चयेन वक्ष्यामि हल् शब्दः जगत् शब्दवत् भवति वा आम् मरुत् इति सामान्यतः हल्लन्त शब्देषु दीयते मरुत् मरुतौ मरुतः इति तत् सदृशमेव सामान्यतः भवति एकः अंशः तत्र वचनानां विशिष्टः अर्थः अस्ति वा इति चेत् सामान्यतः न भवति the actual vachana sometimes it makes this one but many times whether using ekavachana or bahuvachana especially for letters so saying ikaha or ikam doesn't have much of a difference so we just note it in some cases if it is a samastapada it may have some meaning but otherwise it's not very particular the vibhakti is crucial not the vachana or the linga okay so I think that's it if there are any other questions I will take a look gata varge ye prashnaah prishtaah tesham uttarani atra update kritani please note I have created a new sheet for this atsandhi prakaranam so till the samya prakaranam both chapter 1 and 2 we had in the first sheet atsandhi prakaranasya prashnaah tesham uttarani tatra dvitiya sheet madhye the excel is the same the link is the same I have just split the sheet because there are too many questions in the first chapter okay dhanyavadah